पश्चिमबंगाले विधानसभा निर्वाचनस्य चतुर्थ चरणात्मकं मतदानं सद्यः पूर्वमेव 7:00 समारब्धम्। अस्मिन् चरणे 5 जनपदेषु प्रसृतेभ्यः 44 आसनेभ्यः मतदानानि प्रचलन्ति। नागपुरे एकस्मिन् चिकित्सालये अग्निकाण्डः, तत्र 4 जनाः मृत्युम् उपगताः। राष्ट्रपतिना प्रधानमन्त्रिणा च स्वीयाः शोकसंवेदनाः प्रकटिताः। सम्पूर्णेऽपि देशे अधुनावधि भूयोऽपि 43 लक्षोत्तर 9 कोटि लाभार्थिभ्यः कोरोना सूच्यौषधानि वितरितानि सन्ति। शान्तिपूर्णं निष्पक्षं च निर्वाचनं भवेत् इति धिया भूरि संख्यायां केन्द्रीय सुरक्षा बलभटाः उपकल्पिताः सन्ति। अमेरिकायाः राष्ट्रपतिना जो बाइडेनेन $1.30 ट्रिलियन मितस्य वित्तसंकल्पनापत्रस्य घोषणा कृता। प्रस्तावे स्वास्थ्य, शिक्षा, जलवायु परिवर्तन विषयेषु विशेषावधानं प्रदीयते। प्रवर्तमान वर्षस्य IPL क्रिकेट क्रीडायाः आरम्भः सञ्जातः। प्रथमा स्पर्धा मुम्बई इंडियन्स अथ रॉयल चैलेंजर्स बेंगलूर दलयोर्मध्ये भवति। अभिवादे अहमस्मि च अत्र भवतां भवतीनां च स्वागतं। डीडी न्यूज वार्ता प्रसारणेऽस्मिन् अथ वार्ताः। पश्चिमबंगाले विधानसभा निर्वाचनस्य चतुर्थ चरणात्मकं मतदानं सद्यः पूर्वमेव 7:00 समारब्धम्। सायं 7:30 यावत् च प्रचलिष्यति। अस्मिन् चरणे 5 जनपदेषु प्रसृतेभ्यः 44 आसनेभ्यः मतदानानि प्रचलन्ति। अत्र निर्वाचने 50 महिला प्रत्याशिनः समेत्य कुल 73,300 प्रत्याशिनः स्पर्धन्ते। भूयोऽपि 312,000 मतदानकेन्द्राणि स्थापितानि सन्ति। निर्वाचन प्रक्रियायां पारदर्शितां, विश्वसनीयतां च वर्धयितुं प्रत्येकस्मिन् मतदानकेन्द्रे EVM इति मतदानयन्त्रस्य मतदानपुष्टिपत्रयन्त्रस्य चापि प्रयोगः भवति। शान्तिपूर्णं निष्पक्षं च निर्वाचनं भवेत् इति धिया भूरि संख्यायां केन्द्रीय सुरक्षा बलभटाः तत्र उपकल्पिताः सन्ति। सकलेषु अपि मतदानकेन्द्रेषु कोरोना नियमानां पालनं विधीयते। विषाणु पीडितेभ्यः, दिव्यांगजनेभ्यः, 80 अधिक आयु वर्षदेशेभ्यश्च मतदातृभ्यः प्रैषपत्रमाध्यमेन मतदानस्य सुविधा प्रदत्ता अस्ति। महाराष्ट्रस्य नागपुरे एकस्मिन् निजी चिकित्सालये अग्निकाण्डः दुरापन्नः। तत्र 4 जनाः मृत्युम् उपगताः, नैके च व्रणिताः सञ्जाताः। राष्ट्रपतिना रामनाथ कोविन्देन, प्रधानमन्त्रिणा श्रीमोदिना, अमितशाहेन च मृत्युम् उपगतानां परिवारान् प्रति स्वीयाः शोकसंवेदनाः प्रकटिताः। भारते कोरोना विरुद्ध संघर्षः प्रचलति। प्रशासनेन विधीयमानैः प्रयासैः अत्र सफलाः परिणामाः अपि समक्षम् आयान्ति। स्वास्थ्य परिवार कल्याण मन्त्रालयः ब्रूते यत् देशे कोरोना महामारीतः दुष्प्रभावितेषु जनेषु साम्प्रतं यावत् प्रायः 92,213,000 लक्षाधिक कोटि जनाः स्वस्थाः अभूवन्। इत्थं राष्ट्रे महामार्याः स्वस्थतामितिः समेध्य 91.22 परिमिता संवृत्ता अस्ति। विगतासु 24 होरासु प्रायः 961,000 विषाणु पीडिताः स्वास्थ्यलाभं प्राप्य चिकित्सालयेभ्यो विमुक्ताः। अपरत्र सम्पूर्णेऽपि देशे अधुनावधि भूयोऽपि 43 लक्षोत्तर 9 कोटि लाभार्थिभ्यः कोरोना सूच्यौषधानि वितरितानि सन्ति। देशे विवर्धमानानि कोरोना प्रकरणानि आलक्ष्य मन्त्रिमण्डलस्योपवेशनं सञ्जातम्। विदेशमन्त्रिणा, नागरिक उड्डयन मन्त्रिणा, गृह राज्यमन्त्रिणा च साकं समाचरिते समुपवेशने स्वास्थ्यमन्त्रिणा डॉ हर्षवर्धनेन प्रोक्तं यत् कोविड विवर्धनस्य कारणमस्ति यत् जनाः कोविड नियमानुपालने शैथिल्यम् आचरन्ति।
कोविड महामार्याः वर्तमानकालिकस्थितिविषये अमुनोक्तं यत् अधुना 91% स्वस्थताप्रतिशतं सञ्जातम्। अपि च विगते 24 होरावधौ 31,000 1,00,000 प्रकरणानि समक्षम् आयातानि। अपि च 43,900,000 जनाः सूच्यौषधं स्वीकृतवन्तः। 9,43,34,262 doses have been given to people in India of the various priority groups, and in the last 24 hours itself we have given 36,91,511 doses. This figure, in fact, in last week we one day even gave 43 lakh doses. This is probably the highest given anywhere in the whole world. प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे नीदरलैण्डस्य प्रधानमन्त्रिणा मार्क रुट इत्यमुना समम् अन्तर्जालाधृते शिखरसम्मेलने सहभागम् अकरोत्। अत्रान्तरे उभौ नेतारौ द्विपक्षीय सम्बन्धेषु वैश्विकक्षेत्रीय प्रकरणेषु च सविस्तरं चर्चां कृतवन्तौ। प्रधानमन्त्री प्रत्यपादयत् यत् सद्यस्तनेषु दिवसेषु द्वयोर्देशयोर्सम्बन्धः सुदृढः सञ्जातः अस्ति। अपि च तेनोक्तं यत् उभयोः देशयोः सम्बन्धाः समन्वितमूल्याधारिताः सन्ति। हमारे संबंध डेमोक्रेसी और रूल ऑफ लॉ जैसी शेयर्ड वैल्यूज पर आधारित है। क्लाइमेट चेंज, टेररिज्म, पैंडेमिक्स जैसी वैश्विक चुनौतियों पर हमारी अप्रोच एक समान है। इंडो पैसिफिक रेजिलिएंट सप्लाई चेन्स और ग्लोबल डिजिटल गवर्नेंस जैसे नए क्षेत्रों में भी हमारे बीच कन्वर्जेंस बन रहा है। आज हम अपनी स्ट्रेटेजिक पार्टनरशिप ऑन वाटर से इस सिलसिले को एक नया आयाम देंगे। प्रधानमन्त्री नरेन्द्र मोदी आशां प्रकटितवान् यत् साधितेन सम्मेलनेन सम्बन्धाः भूयोऽपि दृढतराः भविष्यन्ति इति। प्रधानमन्त्री प्रावोचत् यत् निवेशपरक प्रोत्साहनस्य फास्ट ट्रैक अर्थात् द्रुतगामी व्यवस्था अपि आर्थिक सम्बन्धान् दृढीकरिष्यति। इन्वेस्टमेंट प्रमोशन के लिए फास्ट ट्रैक मैकेनिज्म की स्थापना भी हमारे मजबूत इकोनॉमिक कोऑपरेशन को नया मोमेंटम देगी। मुझे विश्वास है कि पोस्ट कोविड काल में कई नए अवसर उत्पन्न होंगे जिनमें हमारे जैसे लाइक माइंडेड देश आपसी सहयोग बढ़ा सकते हैं। ब्रिटेनस्य महाराज्ञी एलिजाबेथ द्वितीय इत्यस्याः पतिः प्रिंस फिलिप नामधेयः निधनम् उपगतः। सः 99 वर्षीयः आसीत्। कतिपयदिनेभ्यः रुग्णश्च अवर्तत। प्रिंस फिलिपः महाराज्ञी एलिजाबेथश्च गतशताब्दस्य 47तमे वर्षे गृहस्थाश्रमं प्रविष्टवन्तौ आस्ताम्। अवधेयं यत् एडिनबर्गस्य ड्यूक प्रिंस फिलिपः एकमासं यावत् चिकित्सालये उपचाराधीनः आसीत्। अनन्तरं सः स्वस्थीभूत्वा गृहं सम्प्राप्तः आसीत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रिंस फिलिपस्य निधनम् अनुशोचितम्। तेन ब्रिटेनस्य जनतां राजपरिवारं च प्रति स्वीया संवेदना प्रकटितास्ति। एकस्मिन् ट्वीट सन्देशे प्रधानमन्त्री अलिखत् यत् एडिनबर्गस्य ड्वीक राजकुमारस्य फिलिपस्य निधने ब्रिटेनस्य नागरिकान् राजपरिवारं च प्रति मदीया सहानुभूतिः अस्ति। सः सेनायां नैजः विशिष्टः समयः यापितः आसीत्। सामुदायिक सेवापरेषु उपक्रमेषु अपि सः अग्रणी अवर्तत। ईश्वरः तस्मै आत्मने शान्तिं प्रददातु। प्रधानमन्त्री श्री नरेन्द्र मोदी हरे कृष्ण महताब द्वारा विलिखितस्य ओडिशायाः इतिहासपरकस्य हिन्दी संस्करणस्य विमोचनं कृतवान्।
अवसरेऽस्मिन् प्रधानमन्त्री प्रावोचत् यत् डॉक्टर हरेकृष्ण महताब वर्येण इतिहासः दिग्गोचरीकृतः तथैव सम्मुलिखितश्चापि। प्रधानमन्त्रिणा सबलं प्रतिपादितं यत् वैविध्यपूर्णः ओडिशायाः इतिहासः जनमानसः अवगच्छेत् इत्यस्य महती आवश्यकता वर्तते। ओडिशा का व्यापक और विविधताओं से भरा इतिहास देश के लोगों तक पहुंचे, यह बहुत आवश्यक है। गांधी जी ने जब नमक सत्याग्रह के लिए दांडी यात्रा शुरू की थी तो ओडिशा में हरे कृष्ण जी ने इस आंदोलन को नेतृत्व दिया था। महताब जी ने आजादी की लड़ाई में अपना जीवन समर्पित किया, अपनी जवानी खपा दी। उन्होंने जेल की जिंदगी काटी, लेकिन महत्वपूर्ण ये रहा कि आजादी की लड़ाई के साथ साथ वो समाज के लिए भी लड़े। वाराणसी स्थितं काशी विश्वनाथ मन्दिरम् अथ तस्मिन् एव परिक्षेत्रे स्थितं ज्ञानवापी मस्जिद प्रकरणम् अधिकृत्य गतदिने एकेन न्यायालयेन निर्णयः श्रावितः आसीत्। निर्णये जनानां व्यापकाः प्रतिक्रियाः समागताः। ध्येयमस्ति यत् न्यायालयेन भारतीय पुरातत्व विभागः ज्ञानवापी परिसरस्य सर्वेक्षणाय अथ ततः प्राप्त प्रतिवेदनस्य प्रस्तुत्यर्थम् आदिष्टः अस्ति, येन स्पष्टं भवेत् यत् मस्जिदम् अधः तत्परितश्च पुरातात्विकदृष्ट्या किमस्ति। अमेरिकायाः राष्ट्रपतिना जो बाइडेनेन $1.30 ट्रिलियन मितस्य वित्तसंकल्पनापत्रस्य घोषणा कृता। प्रस्तावे स्वास्थ्य, शिक्षा, जलवायु परिवर्तन विषयेषु विशेषावधानं प्रदीयते। प्रवर्तमान वर्षस्य IPL क्रिकेट क्रीडायाः आरम्भः सञ्जातः। प्रथमा स्पर्धा मुम्बई इंडियन्स अथ रॉयल चैलेंजर्स बेंगलोर दलयोर्मध्ये भवति। उद्घाटन स्पर्धा चेन्नई नगरस्य MA चिदम्बरम क्रीडाङ्गणे आयोज्यते। बेंगलुरु दलेन पणकं विजित्य मुम्बई दलं क्रीडायाः समारम्भार्थं समाहूतम्। मुम्बई क्रिकेट वृन्देन 59,100 धावनाङ्काः अर्जिताः। बंगलुरु दलस्य समक्षं च 60,100 धावनाङ्कानां लक्ष्यं स्थापितम् अस्ति। वार्तावली इति संस्कृत साप्ताहिक पत्रिकायाः प्रसारणम् अद्य सायं 6 वादने, पुनः प्रसारणं श्वः रविवासरे 7:30 वादने भविष्यति। प्रोन्नत विज्ञान संपोषितां चिकित्साम् अतिरिच्य अथर्ववेदायुर्वेदा धृता चिकित्सा सर्वथा भजेत आदरास्पदत्वम्। जो मनुष्य को एक्सटर्नल से निकाल के इंटरनल स्टडी की तरफ प्रेरित करे और उसकी तरफ ज्ञान दे, वो हमारे स्टडी करिकुलम का पार्ट। इस तरह की हमारी अप्रोच डेवलप हो रही है। वार्ता संस्करणमेतत् सम्पद्यते धुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।